ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ಬ್ರಹ್ಮಾಂಡ ಪುರಾಣದಲ್ಲಿ ಗರುಡ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಸ್ತೋತ್ರವು ಸಿಗುತ್ತದೆ. ಆ ಸ್ತೋತ್ರವನ್ನು ಶ್ರೀದೇವಿ ತಾಯಿಯೇ ಹೇಳಿರುವುದು ಮತ್ತು ಆ ಸ್ತೋತ್ರದಿಂದ 2 ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಪಾರಾಯಣ ಮಾಡುತ್ತಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಪಾಪಗಳೆಲ್ಲ ನಾಶವಾಗುತ್ತವೆ, ದುಷ್ಟಶಕ್ತಿ ಸಂಕುಲ ನಾಶವಾಗುತ್ತದೆ, ಆನಂದ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಶ್ರೀಮಂತಿಕೆ ದೊರೆಯುತ್ತದೆ, ಉತ್ತರೋತ್ತರ ಅಭಿವೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ನಾಯಕತ್ವದ ಗುಣವು ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಬೇಸಿಗೆ ಕಾಲದಲ್ಲಿ ಬಾಯಾರಿಕೆ ಮತ್ತು ಆಯಾಸವಾಗುವ ಸಮಸ್ಯೆ ಎಲ್ಲರಿಗೂ ಇರುತ್ತದೆ. ಹೀಗೆ ಆದಾಗ ಕಲ್ಲಂಗಡಿ ಹಣ್ಣನ್ನು ಅಥವಾ ಅದರ ರಸವನ್ನು ಸೇವಿಸಿ. ಈ ರಸಕ್ಕೆ ಸಕ್ಕರೆಯನ್ನು ಹಾಕಬೇಡಿ. ಈ ರೀತಿ ಈ ರಸವನ್ನು ಸೇವಿಸಿದರೆ ಬಾಯಾರಿಕೆ ಹಾಗೂ ಆಯಾಸವು ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಿ ಗರುಡ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ವಿನತಾನಂದನಃ ಶ್ರೀಮಾನ್ ವಿಜಿತಾರಾತಿ ಸಂಕುಲಃ ಪತದ್ವರಿಷ್ಠಃ ಸರ್ವೇಶಃ ಪಾಪಃ ಪಾಪಮೋಚಕಃ. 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 ವಿನತಾನಂದನಃ ಶ್ರೀಮಾನ್ ವಿಜಿತಾರಾತಿ ಸಂಕುಲಃ ಪತದ್ವರಿಷ್ಠಃ ಸರ್ವೇಶಃ ಪಾಪಃ ಪಾಪಮೋಚಕಃ.
विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः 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 विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः
पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः
विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः
पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः
विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः विनतानन्दनः श्रीमान् विजितारातिसङ्कुलः पतद्वरिष्ठः सर्वेशः पापः पापमोचकः